दिया स्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजनमा गणेशः। आचार्य चरणकमले नमो नमः। नारायण। अस्य प्रेजेंटेशन प्रस्तुयताम्। स्वामीचरणः कुत्र मार्गे अस्मि स्वामीचरणः। अच्छा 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 अच्छा। जी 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 स्वामीचरणः। भोवी भट्टनागतः। रामचंद्र महाभागाद सन्ति। अस्मिन् षट्पञ्चाशत्तमे श्लोके सात्वमं न विभर्षि भास्यतां भात्मनो यदसि धर्म ईशितुः। धर्म इति पदम् ईशितुः धर्म यतो हि ईशितुः धर्मरूपासि अतएव त्वम् ईशितुः तत्र परमेश्वरवत् भास्यतां प्रमेयकोटौ भवत्याः अवतारः न भवति इति यत्र इति अस्य तात्पर्यं प्रतीयते। विश्वमेतदिति याहमित्यसौ नामरूपविरहेण निश्चिता सात्वं न विभर्षि भास्यतां भातमनो यदसि धर्म ईशितुः। एतावता यतो हि न हि धर्मी धर्माद् व्यतिरिच्यते न हि औष्ण्यप्रकाशाभ्यां व्यतिरिच्यत इति भात्मनः ईशितुर्धर्मभूता शक्तिरपि भात्मिका एव इति तस्याः जाड्यपरिपन्थित्वं भासकत्वं भास्यत्वाभावो जडत्वाभावश्च युक्त एव इति भावः। अत्र रामचंद्र महाभागा परिपंथी ही जाड्य परिपंथी नाम जाड्य प्रतियोगित्व। एवम् आचार्य। तो जाड्य प्रतियोगित्वं यदि तत्र चिन्मात्रस्य चिद्रूपस्य समिद्रूपस्य परमेश्वरस्य संविद शक्ति रूपा भगवती तर्हि तद्दिशा तु तद्दृश्या जाड्यत्वं नाम न उपलभ्यते। अत्र जाड्यत्वं तु जाड्यपरिपन्थिनी इति पदं विसङ्गतं प्रतीयते। नैव आचार्य। उपरितने यत्रोक्तम् तत्र मन्ये एवं तत्र दृष्टान्ता दीयते। जले प्रतिबिम्बितो अग्निः तत् अग्नित्वेन भासमानोऽपि न औष्ण्यादि संबन्धम् आलभते। तत्र औष्ण्यं न भवति, शैत्यम् एव जलगतं तत्र भासितं भवति। तथैव चित् प्रतिबिम्बितं यत्किमपि जडरूपं तं वस्तुतः जाड्यं न आवहति, चिद्रूपमेव तदस्ति इति कृत्वा जाड्ये प्रतिबन्धित्वं तत्र संगच्छते। अच्छा अच्छा। जाड्य परिपन्थित्वं नाम प्रतियोगित्वम् अत्र अस्मिन् पक्षे न भवति, न भवितुमर्हति। एवमाचार्य। अत्र सर्वस्य चिदात्मकत्वात् जाड्यत्वं जाड्यत्व प्रति यथा इदन्ता अहन्ता इत्यनयोः प्रतियोगित्वम् इदन्तायाः अहन्ता प्रतियोगित्वं यदा भवति तो तद्वत् अत्र जाड्य प्रतियोगित्वं जाड्य परिपन्थित्वम् इत्यस्य अर्थः जाड्य प्रतियोगित्वम् इति न भवितुमर्हति। इदत्तापि वस्तुतः केवलं भासमानैव अन्तातिरिक्ता इदन्तापि नास्त्येव। केवलं प्रतिभासमाना एव।
प्रतिभासमानत्वात् सर्वस्य चिद्रूपत्वमेव अङ्गीकार्यं। जडत्वं तु केवलं तत्र अणुमात्रदृष्ट्या जीवदृष्ट्या जडत्वम् अस्ति। पारमार्थिकदृष्ट्या जडत्वं कुत्रापि न भवितुमर्हति। भासकत्वं भास्यत्वाभावो जडत्वाभावश्च युक्त एव इति हम्म, भावः। एवं हम्म। सम्प्रति ईश्वरे स्थितस्य जगतः स्वरूपे निरुक्तिकत्वे जडत्वे भास्यत्वे च सति अपि चिद्रूपेण कारणात्मना भारूपत्वं सत्त्वेन निर्वाच्यत्वम् अजडत्वं च इति युग्मेन प्रतिपादयन्नाह। ये किमपि क्लिष्टं वर्तते। यदि भवता व्याख्यातुं शक्यते तर्हि भवतां बहु आचार्याः व्याख्यान्ति वयं मैं यत्कवि वदिष्यामि आचार्य भवन्तः पूर्वं व्याख्यानं तु अनन्तरम् अस्माभिः किञ्चित् उच्यते। भावदृक् स्मृतियोक्तम् ईश्वरे शून्यरत्नमवलम्ब्य पुद्गलम् निर्निरुक्तिकम् इदं जगत् स्थितं चिल्लयोर्ध्वग पठात् न तद्तथा। अस्य पदसंगतिः भावदृक् स्मृतिवियुक्तम् ईश्वरे शून्यरत्नमवलम्ब्य पुद्गलम् निर्निरुक्तिकमिदं जगत् स्थितं। जगतः स्थितिः परमेश्वरे कीदृशी वर्तते इत्यस्मिन् प्रतिपादितम्। स्वस्वरूपस्मृतिरहितं भावदृक् भावान् भोक्तृत्वेन पश्यति इति तत्तथा। भावानां भोक्तृत्वेन इदानीं पश्यति तद्भवति भावदृक्। यथा अस्य व्याख्यात्रिणा यादृशोऽर्थः कृतम्। स्मृतिवियुक्तम् ईश्वरे स्मृतिवियुक्तम् आत्मना तत्र तिरोधान स्मृतिवियुक्तम् ईश्वरे शून्यरत्नम् अवलम्ब्य पुद्गलम्। स्वरूप स्मृतिरहितं पुद्गल हे अम्ब भावदृक् भावान् भोक्तृत्वेन पश्यति तत्तथा सर्वपदार्थदर्शी अनेन जीवस्य भोक्तृत्वम् उक्तं भवति स्मृतिवियुक्तं स्वस्वरूप स्मृति रहितम्। भावदृक् भावान् भोक्तृत्वेन पश्यति अर्थात दृक्तया दृश्यत्वेन भावान् पश्यति। भावदृक् तत्तथा सर्वपदार्थदर्शी अर्थात सर्वेषां पदार्थानां तत्र हंता अतिरिक्ता हंता अतिरिक्त चैत्यदशायाम् अतिरिक्त चित्दशायां चिति चिद्रूपेण भावान् इदन्तास्पदं यत्किमपि इदन्तान्तर्वर्ती भावः तत्सर्वं पश्यति। यदा करतलगतामलकवत् यथा भवति सर्वान् लोकान् पश्यति तत्तथा सर्वपदार्थदर्शी अनेन जीवस्य भोक्तृत्वम् उक्तं भवति। स्मृतिवियुक्तं स्वस्वरूप स्मृतिरहितम् आत्मनः नित्यतृप्ति अनादिप्रबुद्ध स्वतंत्र नित्यमलुप्तृक्शक्ति इति स्वरूपस्य विस्मरणपूर्वकं कर्तृत्व भोक्तृत्व दशाम् अर्थात् शुद्धविद्या दशामापन्नः तत्र बहिर्मुखेषु जीवेषु यदानीं बहिर्मुखतया भोगान् पश्यति तादृशः पुद्गलस्थत्वात् लक्षणया तदानीं पुद्गलभावं प्राप्नोति। पूर्यते गलति चेति व्युत्पत्त्या पुद्गलं शरीरम् और सूक्ष्म शरीरम् इति वा शून्यरत्नं जीवं भोक्तृत्वेन अवलम्ब्य इदं भोग्यं निरुक्तिकम् अनिर्वचनीयं जगत् ईश्वरे स्थितम्। अर्थात ये ग्राह्य ग्राहक तद्नाना अनुरूप ग्राह्य ग्राहक भेदात् विश्वरूपं जगत् षट्त्रिंशत् तत्त्वात्मके जगति अस्याभ्यन्तरे ग्राह्य ग्राहक
यद् विभ्रमः वर्तते ग्राह्यग्राहकभेदानाम् आनन्त्यात् आनन्त्यात् जगतः अपि आनन्त्यम्। तो तत्र पुद्गलरूपेण यद् यद् अस्य यस्य अवस्थितिः जीवस्य जीवताम् आपन्नस्य और स्वस्वरूपं विस्मार्य बहिर्मुखतया विषयेषु प्रवृत्तः सन् यह जीवं भोक्तृत्वेन अवलंब्य इदं भोक्तम् इदं भोग्यम् अर्थात् तत्र निरनिरुक्तम अनिर्वचनीयं जगत् निरनिरुक्तम अनिर्वचनीयं तत्र भोक्तृ भोग्य विभाग अत्र अनिर्वचनीयम्। तो ईदृशं जगत् ईश्वरे स्थितम् अर्थात् ईश्वराद् बहिर्भूतं किमपि नास्ति। ईश्वर एव भोक्ता एव भोग्य रूपेण सदा सर्वत्र अवस्थितः। जगदाकारतामापन्नः स ईश्वर एव आत्मानम् आत्मनः नित्यशुद्धबुद्धमुक्तस्वभावं विस्मार्य संकोचमापन्नः जीवभावं पुद्गलावस्थां प्राप्य स जीवः शरीरम् अर्थात् ये रत्नं शून्यरत्नं जीवं शून्यरत्न इत्यस्य अर्थः जीवः अन्यत् किमपि वा। तत्र पुद्गलस्य वस्तुतः सत्तातिरिक्तत्वाभावात् शून्यता एव तत्र रत्नरूपेण भासमाना इत्येव अस्ति। पुद्गलं क्वचित् पुद्गलः पुर्यष्टकम् अपि भवति किम्? सूक्ष्मशरीरद्वया भगवद्भिरेव व्याख्यातं पूरणात् गलनात् च सूक्ष्मशरीरं स्थूलशरीरं न पुद्गलं पुर्यष्टकम् एवं। शून्यरत्नम् अवलम्ब्य पुद्गलं शून्यरत्नम् अवलम्ब्य शून्यरत्नं मन्ये आकाशः वा? तत्येव एवं तत्र वस्तुतः सत्ताभावात् केवलं प्रतीयमानतायामेव तात्पर्यं मन्ये भवितुम् जी शून्यरत्नम् अवलम्ब्य पुद्गलं निरनिरुक्तकमिदं जगत् स्थितं। तत्र ह्यापि महाकविना क्वचित् अत्र दृष्टिसृष्टिवारप्रक्रिया उपैकेन चित् अस्य कृतं यदत्र दृष्टिसृष्टिवारप्रक्रियायाः सङ्केतः वर्तते। हापि तद्वत् निर्निरुक्तकमिदं जगत् तत्र प्रपञ्चस्य व्यावहारिकी पारमार्थिकी वा सत्तां स्वीकृत्य निरनिरुक्तम् इदं निरनिरुक्तम् अनिर्वचनीयख्यातिः अत्र किं निरनिरुक्तिक इत्यनेन अनिर्वचनीयख्यातिः अपि सूच्यते एव। एवं भवितुमर्हति कुतः तत्र युक्त्या तत्र सदसद्भ्याम् अनिर्वचनीयता तत्र अस्ति। युक्त्या सत्त्वं वा असत्त्वं वा वक्तुं न शक्यते। अतः निर्युक्तिकत्वात् अनिर्वचनीयत्वं भवितुमर्हति। पुनः निरनिरुक्तिकम् अनिर्वचनीयं जगत् यस्थितः यत् चिल्लयोर्ध्वगपथात् न तत्तथा। तो जगतः यावत् स्थितिर्भवति अतिरिक्त इदन्ताया यद्वा समुद्रतुलापुटन्यायेन इदन्ताहन्तयोः सामरस्यं यावत् भवति तावदेव जगतः जागतिकानां वा पदार्थानां प्रतीतिर्भवति। सत्य चिल्लयोर्ध्वगपथात् चित्लयात् चिति यदानीं प्रमातुः लयः भवति तदानीम् ऊर्ध्वगततः ऊर्ध्ववर्तिषु स्थितेषु ऊर्ध्ववर्तिषु स्थित्या तथा जगतः प्रमात्रप्रमेय भेदः न उपलभ्यते। एवम् अर्थः समीचीन। एवं अनुत्तरे किं प्रमात्रभावः अनुत्तरत् एकरसं स्वाभाविकं संसिद्धम्। ऊर्ध्वगपथः अनुत्तरः चिल्लय ऊर्ध्वगपथात् न तत्र यः विवर्तते यदि तत्र ऊर्ध्वगे ऊर्ध्वगपथे ऊर्ध्वामनाये केवल हन्ताय एव भवति। दन्ताया केवलं लेशमात्रम् एव तत्र विद्यते। तच्च ऊर्ध्वगचिति लयमापन्नस्य परमेश्वरभावम् आपन्नस्य तच्च न विद्यते। तत्र जगत् न भवति। यतो न किंचित परतो न किंचित विचार्य पश्यामि जगत न किंचित यतो यतो यामि ततो न किंचित स्वात्मावबोधात् अधिगम न किंचित। सप्तात्मनः स्वात्मना स्वात्माभेदेन प्रत्यभिज्ञाने सदी विश्वं जगत नाम न उपलभ्यते। पुनरपि अहमन्नादः तत्रापि उभयोः ऐक्यमेव। अहमन्नादो अहमन् अत्र अन्नाद इति भोग्य इति अन्नाद इत्यस्य आगमिक शास्त्रानुसारे भोग्य इति अर्थः ऊहितुं शक्यते।
एवम् अन्नम् अस्तीति अन्नादः तद् जीवभावेन चिदात्मक तत्त्वं जीवभावापन्नासत् अन्नादः भवति। पुनश्च यदि पर्यवसानम् अनुत्तरे भवति सोऽपि अन्नादः भवितुमर्हति। सर्वं तत्र लीयते। भोक्तृभोग्य विभागश्च तत्र न विद्यते। चिति लयात् ऊर्ध्वं यद्वा चिति लये पर्यवसेयम् ऊर्ध्वगम अर्थात ऊर्ध्वाम्नाय पंथानम उपलभ्य तत् न उपलभ्यते। शांततां भजनाश्रितं पदम शक्तिमात्र जगदेक सगमयत् निर्मल ज्वलन शौचवत् जगत् तत्र हि त्विषि निमज्जितं त्वया। शांतम इति किंच शांततां भवत्, शांततां भवत् परस्पर भविभटागता। जी प्रणमित स्वामी चरण। अजी नारायण। परस्पर विलक्षण जगत भान रूप विक्षोभ रहितम तद्भवति शांतम। परस्पर विलक्षण जगत भान रूप जगत भाष्य भासक भाष्यावभासकत्व भेद रूप क्षोभः यत्र न भवति तस्य नाम शांतम। अनाश्रितं सर्वस्य आश्रयत्वेपि स्वयं आधार रहितम। अत्र अनाश्रितं भवति शिवात् ऊर्ध्वम् अनाश्रितम्। अनाश्रितं भवति शिवस्य अध्वान्तरवर्तित्वम्, अनाश्रितस्य शिवस्य अध्वातीतत्वम्। तो अनाश्रितं सर्वाश्रयत्वेपि स्वयं आधाररहितं जगदमात्र जगदैकसतमः चितिशक्तिमात्र जगतः एकसतम केवलम् आश्रयः ईश्वराख्यं चिद्रूपं परं धाम। अत्र ईश्वर इति स्तुत्य विवेक्षया, नो चेत् तत्र ईश्वर इति ईश्वरपदं नास्ति। परमेश्वर इति उक्तं स्यात् चेत् तत्र क्लिष्टतरं स्यात्। परमेश्वराख्यं चिद्रूपं परमं परपदं धाम निर्मल ज्वलन शौचवत्, निर्मल अग्निवत् निर्मल ज्वलनस्येव यत् शौचं शुद्धि तद्युक्तं तत्र तस्यां त्विषि त्रिडरूपे जगत् प्रागुपवर्णित रूपं त्वया शक्तयो अस्य जगत्कृष्णम् इत्युच्यते। शक्तिरूपया प्रलयादो निमज्जितं प्रविलापितं ही शब्दो विद्वदनुभव प्रसिद्धिं द्योतयति। निश्चयेन तत्र सर्वेषां जाङ्गलिकानाम् आविकानां पांसुलपादानाम् अनुभवः अत्र प्रमाणीकर्तुं न शक्यते। अत एव विद्वदनुभव प्रसिद्धम्। अत्र शून्य शब्देन माया प्रमाता जीवो गृह्यते। ये शून्य रत्नम इति माया प्रमाता जीवः, माया प्रमाता जीव मायाधस्तनीयः शून्य प्रमाता तन्मयो माया प्रमाता एवं एवम् तन्मयो माया प्रमाता तथापि तद्वद पंचकृत्यानि करोति। व्याख्यातं चैव हेमराजेन देह प्राणपदं तावत् चित्त प्रधानमेव। शून्य भूमि अर्थात शून्य रत्न इति देह प्राण शून्य इति एतेषां शैली वर्तते काश्मीरकानां। सुख प्राण सुख प्राण नीलादि प्रपंचम यद्वा देह प्राण शून्यम देह प्राणपदम तावत् चित्त प्रधानम शून्य भूमिर्चित्त संस्कारवत्येव अन्यथा ततो वित्थितस्य स्वकर्तव्यतानु धावनाभावः स्यात्। तो शून्य भूमि स्थितत्वेन अच्छा शून्य भूमि स्थित्वेन जीवस्य शून्यत्व तो एकान्ततः शून्यत्वम् अत्र नास्ति किन्तु देह प्राणपद शून्य इति युक्तं शून्य भूमि अतएव शून्य रत्न इति प्रोक्तम्। चितिश्चित्तं च चैतन्यं चेतनाद्वयमेव च चितिश्चित्तं च चैतन्यं चेतनाद्वयमेव च कलाप्राणशरीरं च पुर्यष्टकमुदाहृतम्। तत्र शून्य भूमि स्थितत्वेन जीवस्य शून्यत्वं ज्ञेयं पुद्गलपदस्य च शरीरे प्रयोगौ बौद्धादिग्रन्थेषु बहुशो दृश्यते। तात्कालिक भाषा साम्याद् अत्रापि कृतः। अनेन व्याख्यात्रिणा अपि अस्य बुद्धसमकालिकत्वम् एव स्वीकृतम्। महाकवेः बुद्धपूर्ववर्तित्वं समकालिकत्वम् उत्तरवर्तित्वं स्वीकृतम्।
एवं दिङ्नागानां पतिपरिरन् स्थूलहस्तावलेपान् तर्हि दिङ्नाग् पदेन सह एव दिङ्नागः अस्ति मेघदूते दिङ्नागानां पतिपरिरन् स्थूलहस्तावलेपान् इत्यत्र पुद्गलपदस्य शरीरे प्रयोगः बौद्धादिषु ग्रन्थेषु बहुशः दृश्यते। पुद्गल इति पुद्गलकायाः अस्तिकाया तत्र जिनेषु अपि वर्तते। एवमाचार्य जैनदर्शनेपि पुद्गलकायाः भवत्येव। सो तात्कालिकभाषा साम्याद् अत्रापि कृतः। आगमशास्त्रे पञ्चसिद्धाः ब्रह्मा विष्णुरुद्र ईश्वर सदाशिव इति ब्रह्मपञ्चकपदेन उच्यन्ते। और निगूढ़े आगमशास्त्रे तत्र किं नाम अनंत विज्ञान मते वातुरनाथ सूत्रे सिद्धयोगिनी सिद्धयोगिनी मेलापकम तत्र सिद्धाः भवन्ति इंद्रियाणि और योगिन्यः इंद्रियाणि तासां वृत्तयः इंद्रियाणां वृत्तयः भवन्ति योगिन्यः तयोः मेलनं तयोः मेलापः भवति विषयेन्द्रियसन्निकर्षजन्य प्रतीदीनां ग्रहणम्। अत्र आगमशास्त्रे अस्मिन्नेव शास्त्रे पञ्चसिद्धाः उपरितने कस्मिंश्चित् श्लोके सिद्धाः ब्रह्मा विष्णुरुद्र ईश्वरः सदाशिव इति ब्रह्मपञ्चकमेव पदेन उच्यते। तेषां च शक्तयो भारत्यादयः उक्ता ता भवन्ति योगिन्यः। तादृशशक्तिकृतश्च सिद्धपञ्चकस्य अर्धनिकरस्य च भाष्यभासकभावो व्याख्येयपद्ये अत्र भ्रातृभासन व्याप्तिभावपदेन निर्दिष्टः। तथा च एवं भाष्यभासक भावसंबंधे सति तत्त्वशक्तिभिस्तेन तेन रूपेण विमृष्टः तत्तद अर्थनिकरः स्वान्तिकगतः तत्त्वशक्तिभिः स्वस्वप्रमात्र तत्सिद्धाभिमुखं प्रापितः सन् प्रकाशस्वभावतः तत्सिद्धप्रकाश्यतामुपगच्छति इति इममर्थं मातृस्तुत्यङ्गत्वेन व्यक्तीकरोति। विपठवान् भविभट्ट जी स्वामी। सिद्धशक्तिमयम भातृभासन सिद्धशक्तिमय भ्रातृभासन व्याप्तिभाव उपयुक्त प्रकाशताम् व्याप्तिभाव उपयुक्त प्रकाशताम् योऽयमर्थनिकरस्त्वदन्तिके योऽयमर्थनिकरस्तुदन्तिके तत्प्रमात्राभिमुखं तनोष्यसौ। तत्प्रमात्याभिमुखं तनोष्यसौ। एवम् अस्य पदसङ्गतिः अत्र अस्य हेयम् योऽयम् अर्थनिकरः सिद्धशक्तिमय भ्रातृभासन मात्र व्याप्तिभावम् उपयुक्त प्रकाशताम् यो अर्थनिकरः त्वदन्तिके तत्प्रमात्र अभिमुखं तनोषि त्वं यो अर्थनिकरः त्वदन्तिके यो अर्थनिकरः तत्प्रमात्राभिमुखं तनोषि असौ तत्प्रमात्र्यभिमुखं तनोषि। तो सिद्धशक्तिमय भातृभासनम् अत्र यद्यपि अत्र ब्रह्म विष्णु रुद्र ईश्वर सदाशिवानाम् एव सिद्धाः और येषां भारती विश्वम्भरा अन्यत् कि रौद्री ईश्वरी और सादाशिवी आसाम एव तत्र शक्ति उपदेन स्वीकारः भवति। तथापि सिद्धशक्तिमय भ्रातृभासन व्याप्ति भाव उपयोग प्रकाशता व्याप्ति से तत्र भातृ भासन भा इति प्रकाशात्मनः एव भातृ अर्थात भासनम और भातृ यत् भासते तस्य व्याप्तिभावेन उपयुक्त प्रकाशताम् भातृभावेन एषां प्रकाशनं भवति। अर्थात भ्रातृभासन व्याप्तिभावे सति एव किं भवति प्रकाशताम् उपयुक्त भवति अर्थात विषयेन्द्रिय घटादीनां प्रकाशः भवति।
योऽयमर्थनिकरस्त्वदन्तिके तत्प्रमात्रमभिमुखं तनोष्यसौ। अयम् अर्थः योऽयम् अर्थनिकरः त्वदन्तिके योऽयमर्थनिकरः तव सन्निकृष्टम् त्वं यतः तत्प्रमात्रीणां तत्ततसिद्धानामभिमुखं सन्निकृष्टं प्रकाशनयोग्यं तनोषि असौ यावदर्थ असौ अर्थनिकरः सिद्धशक्तिमय भ्रातृभासन व्याप्तिभावे सति सिद्धानां ब्रह्मादीनां शक्तयो भारत्याः भारती विश्वम्भराकाराः तद्कृता या भ्रातृभासनयोः अर्धसिद्धरूपयोः व्याप्तिः साहचर्यं तस्याभावे सति सिद्धनिकरयोः भाष्यभासकभावरूपसम्बन्धे सति इति यावत्। अत्र भातृपदेन भाष्यो अर्थनिकरः भ्रातृ भादीप्तौ इत्यस्मिन् भादीप्तौ एव धातुः वर्तते। किं जी दिनेश महाभाग भादीप्तौ हाँ भाति तो भात। अदीप्तौ हाँ जी जी। भात इति भाति जी। भातृ इति भासति इति भातृ भातृ भासयति इति भात ते बनेगा जी भारत। भासते जी जी भाषन्ते। सिद्धशक्ति मय भ्रातृभास सिद्धशक्तिमय भ्रातृभासन व्याप्ति भावे यदा भासः ये भ्रातॄणाम यत भासते यथा भासते तद भासनम और भा दीप्त्यर्थम अन एषां व्याप्ति भावे सति एव न यत्र व्याप्तिवाद काचित् प्रक्रिया अपि भवति न न्यायशास्त्रे। भासर्भावः तत्र अविनाभावेनैव भासते सापेक्षता एव प्रतीतिः अस्ति स्वातन्त्र्येण उभयोः प्रतीतिर्नास्ति। व्याप्तेरसति तत्र भ्रातृभासन भावः न सिद्ध्यते। तथैव जी सिद्धानां ब्रह्मादीनां शक्तयो भारत्याद्याः तद्विकारस्तत्कृता च या भ्रातृभासनयोरर्थसिद्धरूपयोः व्याप्तिः साहचर्यं तस्याभावे सति सिद्धार्थनिकरयोः भाष्यभासकभावरूपसम्बन्धे सति इति अर्थात् भासनक्रिया सिद्ध्यति भानं भवति त्रिसृषु सत्सु एव भानं भवति। अत्र भातृपदेन भाष्यो अर्थनिकरः ये भवतामेव तत्र भातृ इति पदं मन्ये अवैयाकरणं वर्तते भातृ कथं भाष्यो अर्थनिकरः भासनपदेन च करणल्युटन्तेन भासकाः भासनपदेन च करणल्युटन्तेन भासकाः सिद्धा गृह्यन्ते कर्तरि च करणत्वारोषेण भासनपदे करणे ल्युट् प्रकाशतां भासत् प्रकाश्यत इति प्रकाशः कर्मणि घय प्रकाश्यतामिति यावत् उपगतः भवति इति शेषः उपयुक् भवति उपगतः भवति उपयुक् भवति उपयोगी वा भवति उपयोगी भवति अर्थात भासनक्रियायाः सार्थकत्वं फलितार्थत्वं भाष्यभासकयोः भाष्यभासकभान इति एतेषां व्याप्तौ एव भवति। यत्तद् अर्थ तदन्तिके योऽयमर्थनिकरः तत्प्रमात्राभिमुखं तनोषि। वस्तुतस्तु नायमर्थः संगतः प्रतिभाति। उपयुक् इति सम्बन्धस्य अनौचित्यात् तत्र उपयुक् कृद्योगे षष्ठ्या एव युक्तत्वात् उपयुक् उपयुक्तं क्वचित् किञ्चित् ये छन्दोभङ्गं भङ्गः निवारयितुम् उपयोगी इति स्थाने उपयुक् अपि पदं प्रयुज्यते।
व्याप्ति भाव उपयुक्त प्रकाशता अत्र पाठभेदे व्याप्ति भावे उपयुक्त प्रकाशताम् भ्रातृवाहनं विभागः व्याप्ति भावे केनचित् अत्र पुरा यस्य पाण्डुलिपिः आसीत् तेन विदुषा भावे इति अत्र सप्तमी न्यस्तम् अस्य बहवः पाठभेदाः सन्ति और सर्वे पाठ एकैकं पाठभेदम् आय भिन्नं भिन्नं तत्र अस्य अर्थः स्फुरति योऽयमर्धनिकरस्त्वदन्तिके तत्प्रमात्रमभिमुखं प्रमात्राभिमुखम् इति यः अपि माशं मशं कृत्वा छन्दोभङ्गः वारितः तत्प्रमात्राभिमुखं तनोष्यसो तत्प्रमात्राभिमुखं तनोत्यसौ अर्धनिकरः उपयुक्त व्याप्ति भावे उपयोगी उपयुक्त प्रकाशताम् व्याप्ति भावे भ्रातृ भाजन एतेषाम् अन्योन्य व्याप्तिः सति व्याप्ति भावे उपयुक्त प्रकाशताम् अत्र नैयायिकानां व्याप्तिवादः अत्र मन्ये व्याप्तिवादस्य अपि सङ्केतः वर्तते एवम् आचार्य तत्र लिखति वस्तुतस्तु नायमर्थः संगतः प्रतिभाति प्रकाशताम् उपयोग इति सम्बन्धस्य अनौचित्यात् कृतवियोगे षष्ट्या एव युक्तत्वात् यथा कथञ्चित् कृतपूर्वी कटम् इतिवत् कृतपूर्वी कटम् इतिवत् क्रियासामान्यरूपितकर्मत्वम् आदाय क्रियारूप सामान्यम ब्रह्मणे नमः क्रिया सामान्य निरूपित कर्मत्वम् आदाय जाताया द्वितीयायाः पश्चात् उपयोग इति कृदन्तार्थयोगे जात संस्कारस्य अनिवृत्त्या साधुत्वोपपादने साधुत्वोपपादनेऽपि तस्य अगतिक गतित्वात् शिष्टप्रयोगमूलकत्वाच्च इति इत्यत अन्यथा पदयोजनया अर्थः कार्यः तो यतो हि प्रकाशताम् उपयुक्त इति सम्बन्धस्य अनयोः सम्बन्धः समीचीनं न प्रतीयते अतएव अगतिकत्वात् तस्याः कृदन्तार्थयोगे जातसंस्कारस्य अनिवृत्त्या साधुत्व उपपादनेऽपि तस्य कस्य ये कृति नहीं उपयुक्त इति धातु उपयुक्त इति धातोः साधुत्वोपपादनेऽपि तस्य अगतिकत्वात् शिष्टप्रयोगमूलकत्वात् च इति यत अन्यथा पदयोजना अर्थः कार्य तथा ही अस्य पदयोजना एवं पूर्वपदम् अस्य पुरा यद् व्याख्यातं तत् निराकृतम् इदानीम् अस्य पद संगति सुसंगतो अर्थः दीयते यों वा योऽयं त्वया विमृष्टो अर्धनिकरः तदन्तिके स्थितः अदन्तिके इति अस्य अन्तिके इति अभ्यन्तरेऽपि अर्थः भवति सन्निकटे एव अर्थे सन्निकटे एव अस्ति अभ्यन्तरे लक्षणः भवितुमर्हति अन्तिके इति पदं समीचीनम् अन्तिके अभ्यन्तरे तो यस्य पूर्वतरे श्लोके त्वयि स्थितः इति ईश्वरे जगति जगत् ईश्वरे स्थितः इति प्रतिपादितं तो तत्र परमेश्वर अविनाभूतायाम् अपि जगतः स्थितिः तो तदन्तिके इति पदस्य अन्तिके अभ्यन्तरे वा तदन्तिके स्थितः असौ सिद्धिशक्तिमया भ्रातृभासन व्याप्ति भावे सति सिद्धानाम् उपयुक्त सन् प्रकाशताम् विद्युतताम् इति अभिप्रीत्य त्वं तमर्धनिकरं त्वत् प्रमात्राभिमुखं तत्प्रमात्राभिमुखं तनोषि अर्थ प्रमात्र प्रमाण प्रमेय भेदापन्ना भगवती एका एव प्रमात्र प्रमाण प्रमेय भेदाः
भेदापन्ना एका एव भगवती वर्तते अत एव तत्प्रमात्र अभिमुखम तत्र तत्प्रमात्र इति पदेन प्रमात्र भावं प्राप्तायाः तव अभिमुखं तनोषि मया तु एवमेव अर्थः प्रतीयते कश्चित् अर्थान्तरः अपि अत्र सम्भाव्यते किल? तदेव अस्ति विषय विषय भावेन भाव्यमानस्य जगता दृग्दृश्यरूपताया भाति तत्सम्बन्धेनैव भाष्यभाषकता तत्र अस्ति इत्येव तात्पर्यमस्ति तदभिन्नत्वेनापि तत्सन्निकटकत्वेन भासमानस्य दृश्यप्रपञ्चस्य प्रमातृप्रमेयभावो वा यः भवत्कृत एव इत्येव तात्पर्यम्। अन्तिके इत्यस्य सन्निकटेऽपि अर्थे सन्निकटे पुरोवर्ती घटाभासः घटः स्पष्टघटावभासः स्पष्टघटापवासः इत्यादि तत्सर्वं सिद्धशक्ति प्रमात्र भासन भासन भातृभासन व्याप्तिपुरस्सरम् एव भवति सत्यं यावत् भातृभासन व्याप्तिः नहि तावत् केवलम् अस्पष्ट घटाभासः सत्यमस्ति एवं उभयोः ऐक्ये सति स्पष्ट घटावभासः सत्यम् अर्धास्तु तत्पदानां त एव अन्वयमात्रं तु भिद्यते अत्र च अन्वये प्रकाशताम् इति लोडन्त क्रियापदम् लोट प्रकाशताम् तथा चेदुक्तं भवति तत्तद् सिद्धे शक्तिभिः विवृश्य स्वान्तिके स्थापितो वर्धनिकरः सप्रमात्र तत्सिद्धाभिमुखीकृत तत्शक्ति संपादित भाष्य भाषक भाव रूप संबंधम अनुभूय प्रकाश स्वभावता तत्सिद्ध प्रकाश्यताम उपगच्छति इति अत्र च सांख्य शास्त्र छाया लक्ष्यते ये प्रकाश स्वभाव शास्त्र सांख्य शास्त्र छाया लभ्यते लक्ष्यते यथा सांख्यानां बुद्धिविषय सन्निकृष्टा सती स्वगतान् विषयान् स्वामिनी प्रतिबिंबितया पुरुषाय प्रयच्छति इत्येवं पुरुषभोग्या पुरुषप्रकाशात् प्रकाश्याश्च भवन्ति विषयाः तथा अत्रापि विमर्शस्वभावाः शक्तिर्विमर्शेन विषयान् स्वामिनी सन्निधाय स्वतादात्म्यापन्नेभ्यः सिद्धेभ्यः प्रयच्छन्ति इति सिद्ध प्रकाश्या विषया भवन्ति इति भावः अधेदानीं शक्त्या तद्वृत्तिभिः सन्निधाविदस्यैव विश्वस्य दृष्टृत्वं प्रमातृत्वं ग्राहकत्वं च शिवस्य चिद्रूपस्य दुरिक्तिद्वारा तत्तद् विषय सन्निधापनम् एव च शिवे पोषण रूपे अनुग्रह इति आगमसिद्ध्यर्थम् आगमसिद्धम् अर्थं प्रदर्शयितुम् आह पठ्यतां भवि दृष्टता जगति यत् प्रकाशने दृष्टता जगति यत् प्रकाशने यश्च निश्चय विधौ प्रमात्रिता यश्च निश्चय विधौ प्रमात्रिता ग्राहकत्वमपि निश्चितगृहे ग्राहकत्वमपि निश्चितगृहे इत्यतः स एव वृत्तितोषित स तव वृत्तिपोषितः वेत्यतः स तव वृत्तिपोषितः जगति प्रकाशने यत् दृष्टता यश्च निश्चय विधौ प्रमात्रता दृष्टता प्रमात्रता ग्राहकत्वं निश्चितगृहे वेति अतः स तव वृत्तिपोषितः ये निश्चितगृहे भवति निश्चितगृहे तद्घटस्तद्घट इति निश्चितं स्पष्टघटावभासः तस्य ग्राहकत्वम् अपि वेति तत्तः एव तव वृत्तिव्याप्त्या एव तत्सर्वं दृष्टता प्रकाशकत्वं निश्चय तत्प्रमातृत्वम् और निश्चय विधौ निश्चयः भवति किं निश्चयः भवति सावधारणं सावधारणतया यत् ग्राहकत्वम् अपि भवति तत् निश्चितग्रहः तत् सर्वं तव वृत्तिपोषितः तव वृत्तिशबलिता शबलितत्वं शबलिततया एव भवति ग्राह्य ग्राहक और ग्रहणम् इति एव आगमसिद्ध्यर्थं ग्राह्य ग्राहक संवित्ति सामान्या सर्वदेहिषु योगिनां तु विशेषोऽस्मिन् विषये सावधानता
तो अत्र ग्राह्य ग्राहक और ग्रहण भाव आपन्न चितिशक्तिरेव स्वात्मानं त्रिधा विभजति इत्येव अवधानं भवति योगिनां। प्रायशः सर्वो जनाः ग्राह्य ग्राहक ग्राह्यान्तरवर्ती ग्राह्य ग्राहक भेदमात्रैः पर्यवसिताः उपलभ्यते। हेयं वा जगति जगद विषये प्रकाश विषय के प्रकाशने त्वत्कर्तृके प्रकाशने सति यद दृष्टता शिवस्य दर्शनकर्तृता अत्र लिंग सामान्ये नपुंसके प्राग युक्तस्य किम वद इत्यस्य पश्चात् दृष्टता दृश्यत्वेन इत्यनेन संबंधेन लिंग विरोधः। दृष्टता जगति यत् प्रकाशने यश्च निश्चय विधौ प्रमात्रता अत्र लिंग विरोधः यश्च जगद विषये त्वत्कर्तृके निश्चय विधौ सति शिवस्य प्रमात्र पदार्थः वस्तुतस्तु अत्र याच इत्येव पाठ्यम्। यत् च त्वत्कर्तृके त्वया निश्चिता च जगतो गृहे गृहणे शिवस्य ग्राहकत्वम् अपि वर्तते। अतः अस्मात् कारणात् इदं विज्ञायते यत् शिवस्तव शिवः तव वृत्तिभिर्विश्व विश्वविषयाभिः पोषितो विश्वसन्निधापन रूपेण रूप अनुग्रहेण अनुग्रहीतः सन् विश्वं वेत्ति इत्यपि अर्थः समीचीनं लभ्यते। तव वृत्तिपोषितः ग्राहकत्वमपि निश्चितग्रहे तत्र भवति सावधारणाः यत् बुद्धिव्यापारे निश्चितग्रहे ग्राहकत्वम् अपि प्रमातुः अत्र प्रमात्रिता इति पदेन निश्चय परप्रमात्रिता इति स्वीकृतं टीका व्याख्याकारेण निश्चितग्रहे वेति अतः स तव वृत्तिपोषितः स शिवः तव वृत्तिपोषितः। अत्र शिवस्य विमर्शशक्त्या शिवस्य अपि वृत्तिपोषितत्वं वृत्त्या पोषिते सति एव प्रमात्रत्वम् इति प्रतिपादितम्। अत इदानीं सदसदर्थमण्डलं धीमनोऽहङ्कारैः सहितं दशविधमक्षं चेति त्रयोदशकम्। ये किं भवति करणकारण इति विपेक्षया त्रयोदशकम् इदं द्वयमपि शिवस्वरूपभूताय अहन्ताय रूपम् अत्र अहन्ताय परहन्ताय रूपम् इति मन्ये अस्याभिप्रायः। या तु शिवे ग्राह्य ग्रहणयोः उभयोर्नियामिका स्वतन्त्रतासौ शक्तिरूपायाः अम्बायाः अंश इति आगमार्थं विवृण्वन् एतदर्थोपन्यासमुखेन मातरं स्तौति। आस्थितः सदसदर्थमण्डलम् आस्थिता सदसदर्थमण्डलम् धीमनोक्षवपुरस्मितामयः धीमनोक्षुवपुरस्मितामयः यस्त्रयोदशविधः स्वतन्त्रता यस्त्रयोदशविधः स्वतन्त्रता तद्वयोऽहमसौ तवांशकः। तद्वयो अहमसौ तवांशकः। यत् सत् असद अर्थमण्डलम् धी बुद्धिः मनः अक्षः ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि वपो शरीरम् अस्मितादयः एतत् सर्वम् आहत्य किं भवति यस्त्रयोदशविधः स्वतन्त्रता अर्थात् त्रयोदशविधे त्रयोदश रूपे यत् ग्रहणं स्वातन्त्र्येण तत्तत् व्यापारेषु यत् यद् व्यापाराणां ग्रहणरूपस्वातन्त्र्यं यत् भवति तत् त्रयोदशविधस्वतन्त्रता तद्वयोऽहमसौ तवांशकः। तद्वयो त्रयोदशविधौ ग्रहणपदार्थः उक्तं त्रयोदशविधा चात्र बाह्यान्तःकरणावली कार्यवर्गश्च दशधा स्थूलसूक्ष्मत्वभेदतः सदसदर्थमण्डलं सदा गङ्गातु यादिरूपाणाम् असतां च त्रयोदशविधा चात्र बाह्यान्तःकरणावली कार्यवर्गश्च दशधा स्थूलसूक्ष्मत्वभेदतः सद अर्धमण्डलं सतां गङ्गातोयादिरूपाणाम् असतां च मरुमरीचितया
तोयादीनां। तो ये सदसदर्थमण्डलम् इत्यस्य अर्थः यश्च सन्मण्डलम् अर्धमण्डलं च। सदसदर्थमण्डलं सदाम गंगा तो यादि रूपाणाम वसताम और तेषु ये मरीचि मरु मरीचि तो यादि नाम असताम यदमण्डलम पृथिव्यप तेजसाम मूर्तानाम अर्धानाम च असतोश्च अमूर्तयोर वायुव्याकाशयोर अर्थयोर्मण्डलम आस्थितः आश्रितः तद्वयोपि प्रागुक्तग्राह्य ग्रहण ग्रहणयो उभयरूपोपि उभय स्वरूपोपि अहम अहम प्रत्यय गोचरश्चित रूपा शिवः असौ ग्राह्य ग्रहणो भय नियामिका स्वतंत्र स्वतंत्रता ग्राह्य ग्रहण उभय नियामिका स्वतंत्रता तु हे मातः तव अंशकः अंश इव अंशको धर्मः नस्तु वस्तुगत न तु वस्तुगत्या अंशः धर्मधर्मिणोर अभेदात्। अस्य भावः कृष्णः वर्तते यस्त्रयोविध त्रयोदशविध स्वतंत्रता तद्वयोऽहम् असौ तवांशकः। शक्तिरेव तत्तदर्थम उभय भोग्य वस्तु सर्ग द्वारा परस्मिन् पुंसि शिवे तत्तद वस्तु अनुभव जनमानम आनंदम संपादयति इति सर्गस्थित्योः शिवानंद मूर्तिर्भाति। यदा तु सैव भोग्यजातं जगच्चिदंबरे प्रविलापयति तदा भोग्यस्य वस्तुनो अभावेन स एव परः पुमान् संहृतिमयो भाति न तु आनंदमय इत्येवं शिवस्यापि आनंद संपादिकां स्वातंत्र शक्तिं शिवां स्तौति। एक केनचित् अत्र टिप्पणं लिखितं तत्र टिप्पणे पुद्गलम् इत्यस्य पुरी अष्टकम् अपि अर्थः कृतः। तत्तदर्थमय भोग्यलक्षण तत्तदर्थमय भोग्यलक्षण नन्दमूर्तिरयमुत्तमः उपमान् नन्दमूर्तिरयमुत्तमः पुमान् अर्पणेन जगतश्चिदम्बरे अर्पणेन जगतश्चिदम्बरे आतिसंहृतिमयः शिवे तव। भाति संग्रतिमया शिवे तव। अर्थमय पुरा ये सदसदर्थमय इत्युक्तं तत्र अर्थमय भोग्यलक्षण या आनन्दमूर्तिः अयम् उत्तमः पुमान् पुरुषोत्तमः अर्पणेन जगतश्चिदम्बरे यत् अर्थमय भोग्यलक्षण आनन्दमूर्तिः शिवः एव स्वात्मानं आनन्दमूर्तिरूपेण शिवः एव स्वात्मानं बिभर्ति भोग्यरूपेण भोक्ता एव भोग्यरूपेण सदा सर्वत्र अवस्थितः। तो भोग्यलक्षण या मूर्ति सा च शिव एव तां मूर्तिं शिव एव बिभर्ति। अर्पणेन जगतश्चिदम्बरे चिदम्बरे यदानीं जगद्रूप भोग्यम् अर्थात भोक्तृभोग्य और भोग विभागः यावत् नावशिष्यते चिदम्बरे चिदगगने प्रविलापनेन भाति संहृतिमयः शिवे तव तदानीं तव मूर्तिः संवृतिमयो तव रूपं तव स्वरूपं विभाति। तत्र कामकलाविलासे भी अत्र जगतः चिदम्बरे अर्पणं किम् ब्रह्माण्डान्तर्बहिर्धिगपतिरिव स्वात्मयागं करोषि आमावस्यां विगसमिव खे तत्कला शेषमश्नन् ब्रह्माण्डान्तर्गृहपतिरिव स्वात्मयागं करोषि। यदा कश्चित् गृहपतिः यज्वानः अग्निहोत्री ब्राह्मणः गर्गमहाभाग ये विघसं तत्र अग्नौ व्याहृत अग्नौ आहुतयः प्रास्यन्ते तदनन्तरं तस्य अवशिष्टा या कला तस्य विघस यथा विघसं मश्नाति गृहपतिः यज्ञशिष्टं विघसं मश्नाति तथैव भगवान् सूर्य अर्थात सूर्यमण्डलान्तर्वर्ती चैतन्यं
चैतन्यः भगवान् एतेषाम् एतान् कलान् सादाशैवीं कलां स्वस्मिन् संरक्ष्य अवशिष्टान् कलान् चिदगगने प्रविलापय यथा पौर्णमास्याम् आरभ्य अमापर्यन्तम् अमावास्याम् आरभ्य पौर्णमासी पर्यन्तम् तत्र सौन्दर्यलहर्यां तु विधिर्भूयो भूयो निबडयति रिक्तेन गुहरम् यदा ये इदानीं महिलादयः ये किं कुर्वन्ति मेकअप इति नामधेय कुर्वन्ति तो तस्मिन् एकस्मिन् पात्रे क्रीम भवति क्रीम कस्मिंश्चित् ये पात्रे दिव्या इत्यस्मिन् क्रीम संभ्रियते तो एकैकां कलां तेन कलया स्वमुखं लिम्पन्ति तो सा कला न्यूनतां भजते और न्यूनं गच्छन् सर्वान्ते सा रिक्तं न भवति एका कला तस्मिन् अवशिष्टा वर्तते तो विधिः भूयोर्भूयः निबीडयति किम् सौन्दर्यलहर्याम् आगच्छति अतीव रमणीयं मे बहु रोचते निबीडयति भूयेन महसा तो तद्वत् चिदंबरे चिदगगने तत्र आपूर्यमाणे पक्षे नहीं अन्ये अपरे पक्षे रिक्तीभूताः कलाः यदानीं चिदंबरे समर्प्यन्ते तदानीम् एका कला अवशिष्टा कला सा सुरक्षते परमेश्वरेण ततः एव सर्वासामान्यासां कलानाम् उदयः भवति पुनश्च तस्याम् एव विधिर्भूयो भूयो निबीडयति कुहरं निबीडयति तत् कुहरं पुनः तेन विधिना अर्थात् ब्रह्मणा पूर्यते अत्र विधि इत्यनेन परं शिवे विपरीतम् अर्पणेन जगतश्चिदम्बरे भाति संहृतिमयः शिवे तव या एकावशिष्टा कला तया कलया हे शिवे तव संहृतिमयः रूपम् आभाति नो चेत् सम्पूर्णं चिदम्बरे प्रविलीनं स्यात् तो तथा ऊर्ध्वं यदि तत्तु बौद्धानाम् एव तावत् जय जयकारः स्यात् किमपि नावशिष्येत शून्यम् एव तावत् स्यात् तो पुनः कुतस्मात् सृष्टिः समुत्पन्ना भूयः स्यात् प्रतिमीलनम् इत्यस्य सिद्धिः कथं स्यात् इति चेत् तो एका कला तत्र अवशिष्टा तया कलया तव संहृतिमयं रूपं भासते ये मया एवम् एव अस्य अर्थः प्रभाति हे शिवे तत्तदर्थमय भोग्यलक्षणानन्दमूर्तिः तत्तदर्थमयं यद्भोग्यं तेन लक्ष्यमाणो य आनन्दः स एव मूर्तिर्यस्य स तथा भूतः अयम् उत्तमः पुमान् परः पुरुषः शिवः परमपुरुषः चिदंबरे चिदगगने जगतो भोग्यजातस्य तो जगतः जगत् अत्र जगन्नाम तत्र अतिरिक्तेदन्तावतः अतिरिक्तचैत्यदशायां यत्किमपि चैत्यजातं तत्सर्वं भोग्यं भोग्यजातः जगत् पदेन निर्दिष्टम् तव च त्वत्कर्तृकेण अर्पणेन प्रविलापनेन संहरणेन इति अत्र भगवत्याः शरणापन्नानां तत् किं लिखति आसन प्राणायाम यंत्रणा त्रोटनेन तत् किम् अपि आयासः अत्र नैव भवति अनायास एव भगवती स्वयं विश्वं व्यापनोति स्वयं कलात्मिकाः सति स्वयं चिदंबरे स्वयं स्वात्मानं प्रविलापयति तत्र भगवत्याः शरणापन्नेन भक्तेन किमपि प्राणरोधादिकम् आसनादि किमपि न विधेयः संहृतिमयः शिवे तव अधुना लिंगशरीरे सूक्ष्मत्वम् अवाप्य यत्पुर्यष्टकं पंचतन्मात्र मनोबुद्ध्यहंकार रूपम् अत्र व्याख्यागारेण वेदान्तरीत्या पुर्यष्टकं व्याख्यातम् अस्मदादिभ्यः तत्र शैवागमरीत्यापि अस्य पुर्यष्टकं साधितुं शक्यते चितिश्चित्तं च चैतन्यं चेतनाद्वयमेव च जीवकलाशरीरं च सूक्ष्मं पुर्यष्टकं भवेत् इति तादृशं तस्य इदानीम् अग्रिमे श्लोके व्याख्यानं भविष्यति अस्य विचारः श्वः भविष्यति ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थावभासिने Yes.
ये सीधे चौरी वाला रास्ता है, यहाँ से हम लोग चौरी जानते थे, तो सीधे निकलेगा भदोही वाला वो रास्ता, इधर सीधे चौरी वाला रास्ता है। अंदर अंदर जाए तभी गज क्रॉसिंग पड़ेगी।